नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओम नमो भगवते रामकृष्णाय। स्वागतं भवतां सर्वेषाम् अत्र अभ्याससत्रे रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागेन आयोज्यमानः अयम् अध्ययन रूपः यज्ञः भगवतः श्रीरामकृष्ण परमहंस देवस्य जगज्जनन्याः श्री शारदा देव्याः युगाचार्यस्य श्रीमद् विवेकानंद स्वामिनः च दिव्य लीला क्षेत्रस्य बेलुड मठस्य परम पवित्र प्रदेशे विराजमानम् इदं शोध संस्थानं मानित विश्वविद्यालयः डीम्ड यूनिवर्सिटी पंचोत्तर द्विसहस्रतमे संवत्सरे संस्थापिते अस्मिन् मानित विश्वविद्यालये सप्तोत्तर द्विसहस्रतमे वर्षे संस्कृत विभागः आविरासीत्। श्रीमद् विवेकानंद स्वामिनां नामधेयं शिरसा वहन् अयं विश्वविद्यालयः पावने ब्रह्मयज्ञे आत्मानं व्यापारयति। भगवतः श्रीरामकृष्ण परमहंस देवस्य कृपया सुधियां यतिवराणाम् आशीर्भिश्च उत्तरोत्तर नैपुण्य साधन भूतेषु प्रकल्पेषु संस्कृत विभागः अयं सदा उद्यमशीलः। अत्र शिष्टाः शिक्षकाः छात्राः च विभागस्य ध्येयवाक्यं स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् इत्येतद् अनुसन्दधानाः सर्वदा अध्ययने अध्यापने शोध कर्मणि च निमग्न मानसाः पठन पाठनादिना सह विभागे विचार गोष्ठ्यः शास्त्रार्थ व्याख्यानमालाः अभ्यास सत्राणि च यथा समयम् आयोज्यन्ते। सम्प्रति विद्युत अंतर्जाल माध्यमेन ऑनलाइन आयोज्यमाना श्रवण मननानुकूला अंतरराष्ट्रीय अभ्यास सत्रमाला शास्त्रार्थ श्रवणावसरम् उपकल्पयन्ती सुधियां चेतांसि सुखयति। अयम् अत्र पंचमः प्रकल्पः।
प्रथमे अर्थसंग्रहग्रन्थमधीत्य द्वितीये व्याकरणशतकोटिं निरूप्य तृतीये सांख्यकारिकाः समवलोक्य चतुर्थे पाणिनीयतन्त्रे क्रियास्वरूपम् अवधार्य अधुना पंचमम् अवसरम् आगता वयम्। अत्र कौण्डभट्टविरचितस्य वैयाकरणभूषणसारस्य धात्वर्थनिर्णयप्रकरणम् अध्येष्यामहे। अद्य फेब्रुवरी मासस्य 15 दिनाङ्कम् आरभ्य मार्च मासस्य 15 दिनाङ्कं यावत् रविवासरान् विहाय इदम् अभ्याससत्रं वर्कशॉप भविष्यति। शास्त्रार्थावलोकनरूपः अयं यज्ञः पवित्रवेदमन्त्रपाठेन उपक्रम्स्यते। ऋग्वेदीयं विष्णुसूक्तं शुक्लयजुर्वेदीयं योगक्षेमसूक्तं च पठिष्यन्ति। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभागस्य विद्यार्थिनः। श्री गुरुभ्यो नमः। हरिः ओम। सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। हरिः ओम। अथ ऋग्वेदीयं विष्णुसूक्तम्। अस्य सूक्तस्य औचथ्य ऋषिः विष्णुर्देवता त्रिष्टुप्छन्दः ब्रह्मयज्ञजपे विनियोगः। हरिः ओम। विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजांसि यो अस्कभायदुत्तरं सधस्थं विचक्रमाणस्त्रेधो रुगायः प्रतद्विष्णुस्तवते वीर्येण मृगो न भीमकुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेष्वधिक्षियन्ति भुवनानि विश्वा प्रविष्णवे शूषमे तुमन्मा गिरीक्षित उरुगाय यवृष्णे य इदं दीर्घं प्रयतं सधस्थमेको विममे त्रिभिरित्पदेभिः यस्यत्रिपूर्णा मधुना पदान्यक्षीयमाणा स्वधाया मदन्ति य उत्त्रिधातु पृथिवी मुतद्यामेको दाधारभुवनानि विश्वा तदस्य प्रियमभिपातो अशियान्नारो यत्र देवयवो मदन्ति उरुक्रमस्य सहि बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः तावां वास्तून्युष्म सिगमधियै यत्र गावो भूरिशृङ्गा अयासः अत्राहतदुरुगावो
यस्य वृषणः परमं पदमवभाति भूरि हरिः ॐ। अथ शुक्लयजुर्वेदीयं योगक्षेमसूक्तम्। अस्य सूक्तस्य याज्ञवल्क्य ऋषिः राष्ट्राभिमानिनी भारतमातृका देवता यजुश्छन्दः ब्रह्मयज्ञजपे विनियोगः। हरेः ॐ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायतामा राष्ट्रे राजन्यः शूर एकवियोतिव्याधिमः रथो जायतान्दोग्ध्रीं धेनुर्वोढा नडवानाशुः सप्तिः पुरन्धिर्जोखा जिष्णुरथेष्ठाः सभेयो जुवास्य जजमानस्य वीरो जायता निकामे निकामेनः पर्जन्यो वारेखतु फलवत्यो न ओखधयः पच्यन्ताञ्जोगक्षेमो नः कल्पताम्। हरिः ॐ। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। ऋग्वेदीयं विष्णुसूक्तं शुक्लयजुर्वेदीयं योगक्षेमसूक्तं च सस्वरं पठित्वा वैदिकं मङ्गलाचरणं विहितवद्भ्यः प्रियेभ्यः छात्रेभ्यः धन्यवादाः। वैयाकरणभूषणसारग्रन्थस्य अध्ययनं भविष्यति अत्र। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते इति उपक्रान्तः अयं ग्रन्थः भूषणसारः निष्प्रत्यूहं समाप्तिम् अगात्। वयमपि अतः तथा एव आचरामः। वेदमन्त्रपाठेन श्रीलक्ष्मीरमणं विष्णुम् अभिष्टुत्य ततः गौरीरमणं स्तोत्रगानेन नुमः। भगवतः महादेवस्य चन्द्रशेखराष्टकस्तोत्रं गायति ब्रह्मचारी अजातचैतन्य महाराजः। ब्रह्मचारी अजातचैतन्यः रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने योग क्रीडा विज्ञान विभागस्य संयोजकत्वेन संगणकयंत्र विभागे सहायकाध्यापकत्वेन अपि च मानित विश्वविद्यालयस्य अस्य संयुक्त कुलसचिवत्वेन डेप्यूटी रजिस्ट्रार रूपेण च भगवत् सेवा निरतः। ब्रह्मचारिणे अजात चैतन्याय हार्दिकं स्वागतं व्याहृत्य स्तोत्रगानार्थं तम् आह्वयामः। श्री चन्द्रशेखराष्टकम्।
चन्द्रशेखर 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 पाहि माम्। रत्नसानुसरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वर मच्युतानन सायकम् क्षिप्रदग्धपुरत्रयं त्रिदिवालयैरविवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमाम्। चन्द्रशेखर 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 पाहि माम्। चन्द्रशेखर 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 रक्ष माम्। पञ्चपादप पुष्पगन्ध पदाम्बुजद्वय शोभितम् भाललोचन जातपावक दग्धमन्मथ विग्रहम् भस्मदीग्ध कलेवरं भवनाशनं भवमव्ययम्। चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमाम्। चन्द्रशेखर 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 पाहि माम्। चन्द्रशेखर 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 मातवाडन मुख्यचर्म कृतोत्तरीय मनोहरम् पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहम् देवसिन्धु तरङ्गसीकर सिक्तशुभ्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमाम्। चन्द्रशेखर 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 पाहि माम्। चन्द्रशेखर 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 यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुतापरिष्कृत चारुमामकलेवरम् श्वेणनीलगलं परश्वदधारिणं मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वैयमाम्। चन्द्रशेखर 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 पाहि माम्। चन्द्रशेखर चन्द्रशेखर चन्द्रशेखर
कुण्डलीकृत कुण्डलेश्वर मण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामर पादपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं मुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिवर्धनम् चन्द्रशेखर माश्रये मम किं करिष्यति वै चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 भक्तवत्सलमार्चितं निधिमाक्षयं हरितम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवाणिण ऊहुताशन सोमपानिलकाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 विश्वसृष्टिविदायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चम शेषलोकनिवासिनं वीरयन्तमहर्निशं गणनाथयूथसमन्वितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष सुमधुर स्तोत्र पाठेन गौरी रमण नुतिं विहितवते ब्रह्मचारिणे अजात चैतन्य महाराजाय हार्दिकाः धन्यवादाः। अत्र सत्रे पञ्जीकरणं कृतवन्तः भागग्राहिणः 77 विद्यन्ते। तेषु सन्ति विद्यार्थिनः, अध्यापकाः, शोधच्छात्राः, विद्वांसः, अन्ये शास्त्रार्थं शुश्रूषवश्च।
अत्र अभ्याससत्रे समागतानां सर्वेषां भवतां रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागे प्रीतिपूर्वकं स्वागतं व्याहरामः। अद्य अस्मिन् मध्ये अत्र समुपस्थिताः सन्ति अस्य मानित विश्वविद्यालयस्य प्रतिकुलाधिपतयः प्रो चान्सलर पूजनीयाः श्रीमदात्मप्रियानंद स्वामी पादाः। पूर्वं 15 वर्षाणि यावत् पूज्याः अस्य मानित विश्वविद्यालयस्य कुलपतयः अभूवन्। सम्प्रति प्रतिकुलाधिपतिपदम् अधिरूढाः भारतीय ज्ञान परंपरायां बद्धादराः शास्त्राणां संरक्षणे संप्रसारणे च स्वयं निरताः अन्याञ्च प्रोत्साहयन्तः विद्यन्ते। श्रीचरणाः स्वयं वेदान्तस्य अध्ययने अध्यापने मनने निदिध्यासने निमग्नाः। आश्रमवासिनः ब्रह्मचारिणः सन्यासिनः च प्रतिदिनं गीतोपनिषदः सशाङ्कर भाष्याः पाठयन्ति। तेषां व्याख्यानेषु प्रायोगिकं कौशलं वेदान्तस्य मर्म विज्ञान तत्वम् इति सर्वं सम्मिलितं सत् जिज्ञासुषु विशिष्टं बोधम् उत्पादयति। वेदान्ताध्ययने उत्साहम् उद्भावयति च। स नमो वाकं स्वामिनां स्वागतं व्याहरामः। संस्कृत विभागः अयं स्वामिपादानां प्रेम्णा शुभाशीर्भिश्च प्रवर्धते। आशीर्भिः अस्मान् अनुगृह्य शास्त्र व्याख्यान रूपं यज्ञम् इमं स्ववचोभिः प्रवर्तयन्तु इति श्रीचरणेषु सश्रद्धं निवेदयामः। ॐ यश्छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः। This mantra from the Taittiriya Upanishad says, Karnabhyam bhuri vishruvam. Let us go on listening to noble thoughts through our ears. So Swami Japasiddhanandaji has arranged this workshop after workshop. This is the 5th in the series, so that all of us can go on listening. Bhuri Vishruvam, plenty of noble thoughts. This is the 5th in the series, and this will be conducted, as you know, by our assistant professor, Dr. Neeraj Bhargave, who is himself a very good grammarian, and he has studied advanced texts on grammar and can explain them in a very, very simple language. Knowledge alone is not important. How to impart knowledge so that it is easily understood by people is more important than possessing knowledge. There are pundits, there are scholars who have great knowledge and they can impart it in such a way that nobody understands. And they think that sign of scholarship is to make it tough and ununderstandable. Just the opposite of the great acharyas. What to speak of Shankaracharya himself?
The language is so simple, the ideas are so deep and profound, and they are put in a way that even a child can understand. Swami Vivekananda himself, referring to his own life's work, said, to put Hindu ideas into English and make out a dry philosophy, intricate mythology, clear, startling psychology, a religion which is simple, easy, popular, and yet address the minds of the greatest people is a task only those can understand who have attempted it. The dry, abstract Advaita should become living, poetic in everyday life. Out of bewildering yogism must come concrete moral forms. Out of hopelessly intricate mythology should come scientific and practical psychology. And all this must be put in a form that even a child may be able to grasp it. And that is my life's work. Even a child should be able to grasp the highest truths. Swami Vivekananda once famously said, I can teach Advaita to even a child because it's the simplest. And he said, the highest truths are the simplest. On the same day on which he wrote this letter, he writes another letter to his disciple E.T. Sturdy, in which he says, I want to give them means the Westerners, hard, dry reason, soaked in the sweetest syrup of love, made spicy with work and cooked in the kitchen of yoga so that the baby may be able to digest it. So the greatness of these geniuses is to make the profound truths in such a simple language that even people can understand this. So Dr. Bhargave has this uncanny knack of putting difficult text in simple language. Bhushanasara, as all of you know, is an extremely difficult text. This is what I hear. I don't know, I have no much idea of this grammar, except some bits and pieces of Laghusiddhanta Kaumudi, which I studied long ago. But I know it's a very difficult text. And grammar itself, people say, is very difficult. And therefore, the famous stotra by Bhagavan Shankaracharya, in which you said, Bhaja Govindam, Govindam Bhaja Mudhamate, Samprapte Sannihite Kale, Nahi Rakshati Dukrinkarane. When you are just seized by death, Dukrinkarane, memorizing the sutras of Panini are not going to help you. Many people take refuge in the shloka and neglect grammar. But Vyakarana Mukham, it is said, so unless you know Vyakarana well enough, you will not be able to enter in the Vedic Vangamaya. So I'm very happy that a series of workshops have been arranged. Of them, 2 of them I think are in grammar. And today is perhaps the last in the series for this season. And Dr. Bhargave will be delivering this series of lectures. And we are also extremely glad that the keynote address will be delivered by Professor K.E. Devanathan. He himself is a great scholar of Vedanta, Visishtadvaita Vedanta particularly, Vedanta in general, Nyaya, Vyakarana, and so many facets of Sanskrit he knows. He also knows good English. He is presently the Vice Chancellor of the Karnataka Sanskrit University. He has been associated with our university since inception, and he has been a great pillar of support. So we thank him for agreeing to be present here, although online virtually. This word virtual has become very common these days. I was thinking, what is the English translation of Maya? Many of the Westerners wrongly translate as unreal. It is not unreal, it is neither real nor unreal, it is both real and unreal. Sannapya sarna, Ubhayatmigano, Bhinnapya Vinna, Ubhayatmigano, Sangapyananga, Ubhayatmigano, Mahadbhuta, Nirvachaniya Rupa, the Shankara statement in the Vivek Chudamani,
So Maya can be translated now, thanks to COVID pandemic, as virtual reality. So virtually we are seeing Professor K.E. Devanathan, and he will soon address us. So I wish this workshop all success. I'm extremely thankful to K.E. Devanathan ji for having agreed to be present here. We're also thankful to Dr. Neeraj Bhargave for taking the pains to prepare and deliver these lectures. And above all, the head of the Department of Sanskrit and Philosophy, the ever energetic and exuberant Swami Japasiddhananda ji, who always is very happy to conduct workshops so that so many seekers of knowledge can get the benefit. So this is being attended by a large number of scholars all over India and perhaps abroad. So with these words, I wish success for this workshop, and over to Japasiddhananda ji. प्रासंगिकैः वचनैः अस्मान् अनुगृहीतवद्भ्यः श्रीमदात्मप्रियानन्द स्वामी पादेभ्यः स नमो वाकं धन्यवादाः। अस्मन्मध्ये अद्य उद्घाटनसत्रे प्रधानं भाषणं विधातुं समुपस्थिताः सन्ति सम्मान्याः प्रोफेसर का.ई. देवनाथन महोदयाः। महोदयस्य सनमो वाकं हार्दं स्वागतं व्याहरामः। महोदयाः सम्प्रति कर्नाटक राज्ये बेंगलुरु नगरे कर्नाटक संस्कृत विश्वविद्यालये कुलपतयः विद्यन्ते। इमे पूर्वं श्री वेंकटेश्वर वैदिक विश्वविद्यालये तिरुपतौ कुलपतयः आसन्। तिरुपतौ सम्प्रति राष्ट्रीय संस्कृत विश्वविद्यालयत्वेन यत् परिणतं तस्मिन् राष्ट्रीय संस्कृत विद्यापीठे विशिष्टाद्वैत विभागे अध्यापकत्वेन बहूनि वर्षाणि सेवाम् अकार्षुः। तैः अनेके नूतनाः प्रकल्पाः तस्मिन् प्रसंगे आरब्धाः, येन शास्त्राणां संरक्षणम् अध्यापनम् अविच्छिन्नं प्रचलेत्। महोदयस्य अधीने 18 शोधप्रबन्धाः संवृत्ताः, 20 विद्वांसः पारंपरिकशैल्या अध्यापिताः सन्ति। न्याये, मीमांसायां, विशिष्टाद्वैत वेदान्ते, अद्वैत वेदान्ते, वेदेषु अन्य शास्त्रेषु च महती गतिः महोदयस्य। 40 होराः यावत् 240 hours एतावत् कालमितं सचित्र ध्वनिग्रहणं वीडियो रेकॉर्डिंग महोदयेन तत्त्वचिन्तामणि ग्रन्थम् अधिकृत्य सम्पादितमस्ति। नव्यन्यायस्य अयं ग्रन्थः सर्वोच्चः गङ्गेशोपाध्यायेन प्रणीतः कठिनश्च। एतादृशं ग्रन्थं सुबोध सरलं व्याख्याय महती शास्त्रसेवा विहिता महाभागेन। सम्प्रति कर्नाटक संस्कृत विश्वविद्यालये शास्त्र संरक्षणार्थम् अपि च भारतीय ज्ञान प्रसारार्थं च अनेके प्रकल्पाः
क्रियमाणाः सन्ति। एवं भूतः विद्वत् सभासु सभाजितः महोदयः अत्र आगत्य विवेकानंद मानित विश्वविद्यालये अस्मिन् अभ्याससत्रे प्रधानं तात्विकं भाषणं विदधाति इति महतः सन्तोषस्य अवसरः अस्माकं। पुनः प्रोफेसर के.ई. देवनाथन महोदयान् अनुरुन्धे स्वागत वचनपूर्वकं प्रधानं भाषणं विदधातु इति। महोदय। सादरं मम प्रणामान् निवेदयामि। तत्र अस्माकं परमपूज्याः विराजन्ते स्वामिनः आत्मप्रियानंद महाराजाः तथा अन्येपि स्वामिनः तत्र सन्ति। एवं अस्माकं बहुपरिचिताः व्याकरणादिषु नितान्तं निष्णाताः स्वामिनः जपसिद्धान्त आनंद महाभागाः महाराजाः अन्ये च भार्गव महाभागाः विद्वांसः विशेषरूपेण छात्राः भूषणसारस्य इयं बोधनशाला भवति इति अहं नितान्तं सन्तोषम् अनुभवामि। तदपेक्षया अधिकं सन्तोषम् अनुभवामि यत् अहमत्र आहूतः इति। वैयाकरण भूषणसारः महता विदुषा कौण्डभट्टेन रचितः। अयं ग्रन्थः शाब्दबोध निरूपणपरः। शाब्दबोध निरूपणं तावत् बहुषु ग्रन्थेषु वर्तते। तर्हि भूषणसारस्य को वा विशेषः इति चेत् शाब्दबोध निरूपणं वैयाकरणानां कार्यम्। That is the domain of grammarians. परन्तु शनैः शनैः अन्यैः तत्र आक्रमणं कृतं। तत्र नैयायिकाः बहु लिखन्ति, शाब्दबोधविषये बहवो ग्रन्थाः लिखिताः सन्ति। मीमांसकाः बहु ग्रन्थान् अलिखन्, वेदान्तिनोऽपि लिखन्ति तदा तदा। एवञ्च शाब्दबोधविषये शाब्दबोधविषये यत्किञ्चित् कर्तव्यं चेत् वैयाकरणैः कर्तव्यं। भगवान् हरिः भर्तृहरिः तत्कार्यं कृतवान्। भर्तृहरिग्रन्थः प्राचीनग्रन्थः। वैयाकरणाः एवं विभागं कुर्वन्ति, आर्थिकभागः प्रक्रियाभागः इति। प्रक्रियाभागे तत्र सर्वे ग्रन्थाः गच्छन्ति। भाष्यं, कैयटग्रन्थः, उद्योतः, प्रदीपः, तदनुसारी उद्योतः, तदनन्तरं बहवः ग्रन्थाः, शब्देन्दुशेखरः, परिभाषेन्दुशेखरः, सिद्धान्तकौमुदी, प्रभेदाः बहवः ग्रन्थाः सन्ति। प्रक्रियाभागे आगच्छन्ति। आर्थिकभागः इति कश्चन भागः, यस्मिन् भागे शब्दबोधविचारः वर्तते। तत्र भवति मञ्जूषा ग्रन्थः, ततः पूर्वतनः ग्रन्थः भूषणसार ग्रन्थः, ततः पूर्वतनः ग्रन्थः भूषणं वैयाकरणभूषणम् इति ग्रन्थः। एतस्य सर्वस्यापि मूलं हरिकारिका, भर्तृहरिकारिका। एवं रीत्या तत्र ग्रन्थानां रीतिः वर्तते। भर्तृहरिकारिकास्तु अत्यन्तं विस्तृता। यावदहं जानामि भर्तृहरिकारिकाणां व्याख्यानं यथावत् कर्तुमेव न शक्यते। यदि व्याख्यानानि हेळाराजीयादीनि सन्ति तत्र पूर्णानि न भवन्ति इति मे आशयः। कुतः
भर्तृहरिः महान् केन अभिप्रायेण उक्तवान् इति अवगतौ एव क्लेशः वर्तते। तथापि महान्तः बहु परिश्रमं कृत्वा व्याख्यातवन्तः। व्याचिख्यासया अन्येपि नवीन विद्वांसः प्रयतन्ते। भवतु, नवीन ग्रन्थेषु भूषणसारः एव अत्यन्तम् उपकारकः भवति। अत्र धात्वर्थविचारः वर्तते, नामार्थविचारः वर्तते, आख्यातार्थविचारः वर्तते, तदनन्तरं निपातार्थविचारः, क्वाप्रत्ययार्थविचारः, नञर्थविचारः, स्फोटवादः वर्तते। सर्वेपि विषयाः अत्र अस्माकम् उपादेयाः वर्तन्ते। अहं तु कांश्चन विषयान् अत्र स्थालीपुलाकन्यायेन विवरीतुं न स्प्रष्टुम् इच्छामि। धात्वर्थः कः इति महान् विचारः। तत्र मण्डनमिश्रस्य मतं वर्तते फलं धात्वर्थः, व्यापारः आख्यातार्थः। पार्थसारथिमिश्राणां मतं वर्तते व्यापारो धात्वर्थः, तदनुकूलव्यापारः आख्यातार्थः इति। नैयायिकानां मतं वर्तते फलं व्यापारश्च धात्वर्थः, कृतिः प्रायः आख्यातार्थः इति अस्ति। एवं तत्र तत्र मतभेदाः सन्ति। वैयाकरणाः ब्रुवन्ति तत्र धात्वर्थः भावना उत्पादन क्रिया इति। एतेषां रीतिः विलक्षणा। तत्र फलानुकूलाः सर्वेपि व्यापाराः तत्वेन धात्वर्थाः भवन्ति। तत्वेन इत्यस्य कोऽर्थः चेत् पश्यन्तु, पाकः पचति इति धातु, पचति इति धातुः प्रसिद्धः। तत्र उच्यते सर्वधातुषु प्रधानभूतः धातुः पच धातुः एव। पच धातु विषये महान् विचारः भवति। तत्र पश्यन्तु, पच धातुः वर्तते। पाकः नाम कः इति चेत् विक्लित्ति अनुकूलव्यापारः। विक्लुप्तिः इति केचन लिखन्ति, विक्लित्तिः इति भवेदिति मम भाति। विक्लित्तिः व्यापारश्च विक्लित्ति अनुकूल व्यापारः इति भवति। विक्लित्ति अनुकूल व्यापारः कः भवितुमर्हति? फूत्कारः, मण्डश्रावणं, ज्वालायाः वर्धनं, मण्डश्रावणं, तत्र येधस्य स्थापनं, पुनः पुनः स्थापनं, एवं सर्वं वर्तते। अधिश्रयण प्रभृति अधश्रयण पर्यन्तम् इति लिखन्ति केचन। एवं पाको नाम बहवो व्यापाराः। वैयाकरणाः किं वदन्ति? न केवलम् एते व्यापाराः, अन्येपि व्यापाराः सन्ति। के व्यापाराः? तण्डुलाः तत्र निक्षिप्ताश्चेत् तदाधारत्वम् एकः व्यापारः। काष्ठानां ज्वालनम् एको व्यापारः इति। सर्वानपि व्यापारान् विशेषरूपेण धात्वर्थत्वेन ते स्वीकुर्वन्ति। अयं विशेषः। तेषु व्यापारेषु प्रयत्नं कृतिमपि अन्तर्भावयन्ति। नैयायिकादयः कृतिः आख्यातार्थः इति पृथक् कुर्वन्ति।
मीमांसकाः अपि कृतिं भावना इति नाम्ना पृथक् आख्यातार्थत्वेन अङ्गीकुर्वन्ति। एते तावत् कृतिमपि फलानुकूल व्यापारत्वेनैव स्वीकुर्वन्ति। किमर्थं तथा स्वीकुर्वन्ति? तत्र कः लाभः? तत्र कः लाभः इति प्रश्नः। अयं लाभः स्थाल्य विवक्षातः कारकाणि भवन्ति। स्थाल्या पच्यत इत्येषा इति वर्तते किल। स्थाली पचति, स्थालिस्थे व्यापारे स्थाली स्वतन्त्रः कर्ता। स्थाली पचति, काष्ठं पचति इति प्रयोगः इष्टः। तर्हि यदि भवान् कर्तृत्वं न कृतिरेवेति वदति, तर्हि स्थाल्याः कथं कर्तृत्वं भवति, काष्ठस्य कथं कर्तृत्वं भवति इति प्रश्नः भवति। तदर्थम् एते किं कुर्वन्ति? सर्वेषां कारकाणां व्यापारः धात्वर्थाः भवन्ति। धातुपात्तं व्यापाराश्रयत्वं कर्तृत्वं सर्वं वैवक्षिकम् इति एतेषाम् आशयः। पश्यन्तु, कश्चन प्रश्नः भवति, सर्वं वैवक्षिकम् इत्युक्तौ कदाचित् अहं स्थालीस्थं व्यापारम् आधारत्वरूपं व्यापारम् इच्छामि, विवक्षामि। तथैव चैत्रनिष्ठं व्यापारमपि विवक्षामि। तर्हि चैत्रः स्थाली पचति इति प्रयोगः भवति वा? न भवति, न भवति। सर्वेपि व्यापाराः यद्यपि धातुपात्ताः भवन्ति, परन्तु धातु उपात्ताः इत्युक्तं धातुना यदा यः व्यापारः विवक्ष्यते तद्व्यापाराश्रयत्वं कर्तृत्वम्। तदर्थम् एते वैयाकरणाः तत्त्वेन रूपेण सर्वेपि व्यापाराः धात्वर्थतया स्वीकुर्वन्ति। धात्वर्थविषये अयं विचारः। एकैकस्मिन् विषये एकैकं विषयं अहं तु यावत् स्मरामि तद् वदामि। अहम् अत्यन्तम् अलसः, प्रिपेर् कर्तुं मम तत्र सहनं नास्ति। तथापि यत् पठितं शास्त्ररीतिम् अनुसृत्य एव वदामि प्रायः इति मन्ये। धात्वर्थविषये बहवः विचाराः सन्ति। अनन्तरं सिद्धक्रिया, साध्यक्रिया, इदं तु अत्रैव लभ्यते, अन्यत्र न लभ्यते। पाकः इत्यत्र सिद्धक्रिया, पचति इत्यत्र साध्यक्रिया, घञन्तस्थले सिद्धक्रिया, अन्यत्र तु साध्यक्रिया। एवं धात्वर्थविषये एतादृशाः बहवः विचाराः सन्ति। नामार्थविषयेपि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति कारकविषयेपि तत्र प्रातिपदिकार्थः कः इति विचारः वर्तते। पाणिनिस्तु प्रातिपदिकार्थमात्रे प्रथमा इत्याह। मुख्यः विषयः अत्र मुख्यतया केचन विषयाः सन्ति। अहं तु चत्वारः विषयाः अस्मिन् भूषणसारे मुख्यतया भवन्ति इति मन्ये। समासशक्तिविचारः। समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवत्। अद्भुतवाक्यमिदं। महान् विचारः क्रियते नैयायिकैः, कथं समासे पृथक् शक्तिर्भवति, व्यपेक्षा, अर्थी, एकार्थी भावः इति शक्तिद्वयं, तद्विषये महान् विचारः वर्तते। अनन्तरं नञर्थविषये आरोपितत्वं नञर्थः, अभावो नञर्थः इति पक्षद्वयम् उक्तमस्ति। तत्र अभावो नञर्थः इति पक्षे एव तत्र आदरः अस्ति। तृतीयः विषयः स्फोटवादः। यद्यपि मञ्जूषायामपि एते विषयाः सन्ति, मञ्जूषा तु ईषदर्वाचीनः ग्रन्थः।
एतदनन्तरम् आगतः ग्रन्थः स अधिकमपि तत्र निर्वक्तिविषयान् आचार्यः नागेशभट्टः चतुर्थः विषयः अत्यन्तम् इष्टः विषयः अभेदैकत्वसंख्या बोधः इति अभेद एकत्वसंख्या बोधः एतत् चतुष्टयम् अत्र अत्यन्तम् आवर्जकमस्ति इति मम भावः पश्यन्तु समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवत् इत्युक्तम् पङ्कजम् इत्यत्र एका अतिरिक्ता शक्तिः स्वीक्रियते किल तद्वत् राजपुरुषः इत्यत्रापि एका अतिरिक्ता शक्तिः स्वीक्रियताम् इति तत्र ग्रन्थकारः पृच्छति को नाम एकार्थी भावः का नाम यपेक्षा इति चेत् केचित् छात्राः भवेयुः अत्र तेषां कृते अहं वदामि विशिष्टा अपेक्षा व्यपेक्षा वाक्ये व्यपेक्षा भवति समासे तु एकार्थी भावः भवति व्यपेक्षा नाम पृथक् शक्तिः इति स्वीकरोतु समासे तु यदि एका शक्तिः नाम राजपुरुषः इत्यत्र राजपदस्य राजनि शक्तिः पुरुषशब्दस्य पुरुषे शक्तिः इति अन्ये वदन्ति एते वदन्ति तथा भवतु नाम राजपुरुष इत्यस्य तु समासस्य एका विशिष्टा शक्तिः वर्तते एका शक्तिरस्ति सा शक्तिः एकार्थी भावः इत्युच्यते विशिष्ट एकार्थ बोधकत्वं पंकज शब्दवत् इति पंकज इत्यत्र पंके जायते इति पंकजम् न प्रत्ययः भवति तत्र पंकजम् इत्यत्र योगव्युत्पत्तिः अस्ति तथैव रूढिरपि अस्ति अधिका शक्तिरस्ति अधिका शक्तिः अपि तत्र वर्तते तद्वत् अत्रापि अधिका शक्तिः स्वीकर्तव्या यस्याः शक्तेः नाम एकार्थी भावः इति तत्र विवरणं बहु कृतमस्ति नैयायिकाः नाङ्गीकुर्वन्ति राजपुरुषः इत्यत्र अवयव अर्थ ज्ञान विरहिणां राजपुरुषपदात् बोधः भवति वा अतः तत्र पृथक् शक्तिः अतिरिक्ता न स्वीकर्तव्या अवयव शक्त्यैव निर्वाहः इति नैयायिकानां तत्र रीतिः मीमांसकानामपि तथैव अभिप्रायः तत्र परन्तु समासशक्ति विषये तत्र एते ग्रन्थकाराः विस्तृत रूपेण निरूपणं कुर्वन्ति तत्र एकैक समास विषये ते निरूपणं कुर्वन्ति कथम् एकार्थी भावः इति सुपां सुपातिहा नाम्ना इति तत्र अस्य प्रकरणस्य आरम्भः तत्र ये पाठयन्ति ते आचार्याः सम्यक् पाठयिष्यन्तेव समासे खलु भिन्नैव शक्तिः पङ्कजशब्दवत् बहूनां वृत्तिधर्माणां वचनैरेव साधने स्यान्महद्गौरवं तस्माद् एकार्थी भाव आश्रितः बहु अद्भुत विषयः अद्भुतं तत्र विभाषा इति एकं सूत्रमस्ति विभाषा समास विधिः विभाषाधिकारीय परन्तु विभाषा इति सूत्रं न विधायकम् इति सिद्धान्तः एकार्थी भाव स्वीक्रियते चेत् तत्र विधायकत्वं न भवति यदि एकार्थी भावः न स्वीक्रियते तर्हि किं भवति विधायकत्वं भवेत् अतः अस्माकम् इच्छा विवक्षातः किल समासः भवति
राजपुरुषः इति ब्रूमः, कदाचित् राज्ञः पुरुषः इति ब्रूमः। अस्माकं विवक्षातः एवं भवति। बहूनां वृत्तिधर्माणां वचनैरेव साधने, वृत्तिधर्माणां वृत्तिशब्देन अत्र समासः उच्यते। तत्र वचनस्य साधनं क्रियते चेत् महत् गौरवं भवति। यदि अतः एकार्थी भावः आश्रीयते चेत् तत्र तु विभाषा इति सूत्रम् अनुवादकम् इति वक्तुं शक्यते। एवञ्च सविशेषणानां वृत्तिर्न वृत्तस्य विशेषणयोगो न इत्यपि एतेषां मते विधायकं नास्ति। एवं एतादृशाः बहवः विषयाः अत्र समासशक्तिविषये वर्तन्ते। असूर्यं पश्याः राजदाराः इत्यस्ति, असमर्थसमासः इति वर्तते। एतत् ज्ञातव्यं। समर्थः पदविधिः इति सूत्रमस्ति। पदसम्बन्धी विधिः समर्थाश्रितो बोध्यः। विधीयते इति विधीयमानः विधिः। विधीयमानं सर्वमपि समर्थाश्रितं भवति इत्युक्तौ असूर्यं पश्याः राजदाराः इत्यत्र असूर्यं पश्याः इति समासः, तत्र सामर्थ्यं नास्ति इति वदन्ति। एतादृशाः बहवः विषयाः अत्र समासशक्ति विचारे वयं पश्यामः। अभेदैकत्व संख्या विषये किञ्चित् वदामि। का नाम अभेदैकत्व संख्या? कुत्रापि ग्रन्थे नास्ति, अत्रैव अस्ति इति मन्ये। तत्र राजपुरुषः इति कश्चन प्रयुक्ते। राज्ञः पुरुषो वा, राज्ञां पुरुषो वा, राज्ञोः पुरुषः वा किमपि ज्ञायते वा? न ज्ञायते। तदानीं ज्ञायमाना संख्या अभेदैकत्व संख्या। सामान्यतः तत्र बहुभिः ओषधिभिः तत्र कश्चन रसः पुष्पे आधीयते। रसः वा मधु आधीयते। तत्र तावत् विभागेन रसाः ज्ञातुं न शक्यन्ते। प्रथमतः तद्वदेव अभेदैकत्व संख्या। प्रथमतः संख्यात्वेन रूपेण संख्या ज्ञायते, अनन्तरम् एकत्वत्वादिना एकत्वद्वित्वादि संख्या ज्ञायते। अभेदैकत्व संख्या इति नाम अस्मिन्नेव ग्रन्थे वर्तते। अभेदैकत्व संख्या निर्णयः अस्मिन्नेव ग्रन्थे मया तत्र ज्ञातम्। अन्यत्रापि अस्ति वा न जाने। तद्वत् निपातार्थ विषये तत्र अनेन बहु पराक्रान्तं वर्तते। मया उक्तं किल नञर्थ विषये महान् विचारः प्रायः 30 वत्सरेभ्यः प्राक् आसीत्। आरोपितत्वं नञर्थः इति केचन आचार्याः, अभावः नञर्थः इति अपरे आचार्याः। तत्र एते सर्वेपि व्याकरणग्रन्थान् आश्रित्य तत्र लेखनं व्यधाशिशुः सः मया दृष्टः। परन्तु पक्षद्वयमपि अत्र वर्तते। अभावः नञर्थः इति पक्षः एव अनेन ग्रन्थकारेण स्वीकृतः। अनन्तरम् अस्मिन् ग्रन्थे विशेषः देवता तद्धित निर्णये तावत् सास्य देवता इत्यादिकम् उक्त्वा मीमांसकमत परिचयमपि तत्र ददाति। एकम् उदाहरणं वदामि। पशुना यजेते इत्यत्र एकत्वं विवक्षितम्। पशुगतम् एकत्वं विवक्षितम्। एकपशुना यागः कर्तव्यः। अन्यत्र पश्यतु वषट्कर्तुः प्रथमभक्षः इति एकं वाक्यमस्ति। तद्विषये विचारः अपि अनेन कृतः। तत्र वार्तिकमपि अनीतं। तद्धितविचारे देवता तद्धितविचारे आमिक्षां देवतायुक्तां वदत्यैवैष तद्धितः आमिक्षापदसान्निध्यात् तस्यैव विषयार्पणम् इति कुमारिलभट्टवार्तिकम् आश्रित्य अनेन विचारः कृतः। मया एकैकं तु वस्तुतः विवरणीयं वर्तते।
एवमेव उच्यते चेत् कोऽपि लाभः नास्ति, समयः न भवति इति कृत्वा मया तत्र कीनोट् अड्रेस् इति किल उक्तमस्ति, अतः किञ्चित् तत्र श्रावयामि तावदेव। एवमेव वषट्कर्तुः प्रथमभक्षः इत्यत्र पश्यन्तु, वषट्कर्तुः प्रथमभक्षः इत्यत्र मीमांसकाः वदन्ति प्रथमभक्षः इत्यत्र भक्षणम् उद्दिश्य प्राथम्यं विधीयते इति न वक्तुं शक्यते। एकप्रसरता भङ्गः इति तत्सर्वम् अनेन आनीतम्। एकप्रसरता नाम एकं पदं विधेयं वदति चेत् उद्देश्यं न वदति, तत्र अनुवाद्यं वदति चेत् विधेयं न वदति। उद्देश्यत्वम् अनुवाद्यत्वं प्रधानत्वम् इति एकं त्रिकम्, विधेयत्वम् उपादेयत्वं विधेयत्वं गुणत्वम् इति अपरं त्रिकम्। एकस्मिन्नेव पदे इदं त्रिकद्वयमपि न बोध्यते इति मीमांसकानां मतम्। अतः प्राथम्य विशिष्टं भक्षणान्तरमे विधीयते इति मीमांसक सिद्धान्तः। स सिद्धान्तः एतैः कुत्रचित् उपपादितः वर्तते। अभेदैकत्व संख्या विषये तु उक्तमस्ति, तत्रापि मीमांसा न्यायः आगतः। अभेदैकत्व संख्यायाः वृत्तौ भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायाद्यथोच्यते। कपिञ्जलान् आलभेत इति मीमांसा वाक्यं, तत्र वेदवाक्यं। तत्र कपिञ्जलान् पक्षिविशेषः, कपिञ्जलान् आलभेत इत्यस्ति। कपिञ्जलानाम् आलम्भः कथं भवितुमर्हति? कपिञ्जलानाम् आलम्भः कथं भवितुमर्हति? कपिञ्जलानाम् आलम्भो नाम स्पर्शः, स्पर्शपूर्वकं तस्य किं भवति? हिंसा। कति कपिञ्जलानाम् इति चेत् त्रित्वमेव। कपिञ्जलान् इत्यत्र सामान्यतः बहुत्वं ज्ञायते, तृतीये पर्यवसानं कथं क्रियते? प्रथमातिक्रमे मानाभावात् तृतीयेनैव बहुत्व सिद्धौ त्रयः कपिञ्जलाः आलम्भनीयाः इति। एतत् सर्वं मीमांसा न्यायमपि तत्र अयं प्रतिपादयति। स्फोटवाद विषये तत्र अखण्डस्फोटः, अखण्डवाक्यस्फोटः एव तत्र तत्त्वं ब्रह्मतत्त्वम् इति उच्यते एतैः। परन्तु बहवः स्फोटाः, वर्णस्फोटः, पदस्फोटः, एवं बहवः स्फोटाः उच्यन्ते। तत्र मञ्जूषायामपि उक्तमस्ति, अत्रापि वदति, तत्र विचारः क्रियते चेत् अखण्डवाक्यस्फोटः एव एतेषां सिद्धान्ते वास्तविकः इति स्वीक्रियते। अनन्तरं नैयायिकादिभिः यत्र विचारः कृतः वर्तते, कथं तत्र त्वाप्रत्ययस्थले अभिधानं केन क्रियते इति विषये प्रधानेतरयोर्यत्र द्रव्यस्य क्रिययोः पृथक् शक्तिर्गुणाश्रयः तत्र प्रधानम् अनुरुध्यते इति। यत्र आचार्याः वदन्ति प्रधानशक्ति अभिधाने गुणशक्तिः अभिहितवद् भासते। उदाहरणं वदामि वा? तत्र भुक्त्वा ओदनं भुक्त्वा व्रजति, ओदनं भुक्त्वा व्रजति इत्यस्ति। चैत्रः ओदनं भुक्त्वा गम्यते चैत्रेण इत्यत्र कथम्? इत्यादि विषये अभिधानं किम् आख्यातेन स्वीक्रियते, त्वाप्रत्ययेन स्वीक्रियते इत्यादि विचारः कृतः वर्तते। तत्रापि कश्चन विचारः वर्तते, तत्र ये तत्र प्रतिपादयन्ति तैः निरूपणीयम् इति अस्माकम् आशा वर्तते। वाक्यस्फोटः अतिनिष्कर्षे तिष्ठति इति मतस्थितिः। वाक्यस्फोटः अतिनिष्कर्षे तिष्ठति इति मतस्थितिः इति वाक्यस्फोटमेव स्फोटवादे अयम् अन्तिमतया वदति। एवं भूषणसारे तत्र बहवः मुख्याः विषयाः सन्ति। अहं तावत् किञ्चित् विलम्बेन आगतवान्,
अतः तदर्थं क्षन्तव्यः अस्मि। अस्माकं स्वामिनः आत्मप्रियानन्द महाराजः अस्मासु अत्यन्तं तत्र प्रीतियुक्ताः वर्तन्ते, दयमानाः सन्ति। अहमपि तत्र विवेकानन्द विश्वविद्यालयं, मानित विश्वविद्यालयं सर्वथा अहं स्मरामि, यतः तत्रत्याः छात्राः, पूर्वछात्राः तत्र दृश्यन्ते चेत् तेषां संस्कृतभाषणेन मम तु महान् सन्तोषः भवति। अहं तु ये भाषायां निपुणाः भवन्ति तेषु अत्यन्तं वत्सलः भवामि, यतः मम तद् नागच्छति, भाषायां तथा वेगः मम नास्ति। आलोच्य एव शब्दान् तत्र गृहीत्वा अहं भाषणं करोमि। मम मातृभाषायामपि तथैव अहं भाष्ये। अयं विश्वविद्यालयः बहु कार्यं करोति। अत्यन्तं तत्र लघुविश्वविद्यालयः भवति, बहवः छात्राः न सन्ति। तत्र छात्राः सर्वेपि मणयः भवन्ति। तत्र गुरुकुलेषु 4-5 वा पठन्तु शास्त्रं, ते तु समीचीनाः भवन्ति। 1000, 2000, 3000 जनाः पठन्ति चेदपि सामान्य विश्वविद्यालयेषु तत्र केचन एव बहिः उत्तमतया आगच्छन्ति। अयं तावत् अत्यन्तं समीचीनः अवसरः। तत्र भूषणसारे बहवः विषयाः तत्र चिन्तनीयाः सन्ति। समाजशक्तिविषये सापेक्षम् असमर्थवत् भवति इति भाष्यमस्ति। किं नाम सापेक्षत्वम् इति तत्र विचारणीयमस्ति। सापेक्षत्वं नाम पदान्तरसापेक्षत्वं, विरुद्धस्य राजमातङ्गः इत्यत्र न भवति इति वदन्ति। एतादृशाः बहवः विषयाः तत्र सापेक्षत्वं नाम किम्। अनन्तरं सापेक्षत्वे सत्यपि तत्र दोषः नास्ति इति शेखरादिषु श्लोकः उपात्तः वर्तते। येषां गुरुकुलादिना इति। तत्र मञ्जूषा ग्रन्थः अवश्यं तत्र द्रष्टव्यः। एतत् सम्बन्धितया सर्वं द्रष्टुं तु शार्ट् टर्म् कोर्स् मध्ये न भवति। तत्र ये पाठकाः सन्ति, ये तत्र पाठयन्ति अध्यापकाः, विद्वांसः, तैः तत्र विद्यमानाः विषयाः वक्तव्याः इति मम आशा वर्तते। शाब्दबोधः कश्चन सागरः। अहं तु व्युत्पत्तिवादं, भाटरहस्यं च बहुवारं दैवात् भगवतः अनुग्रहेण पाठितवान्। भूषणसारं तु एकवारमेव पाठितवान्। तत्र विषयाः, स्मृताः विषयाः इदानीं निवेदिताः। अत्र कार्यक्रमस्य ये संयोजकाः भवन्ति अत्यन्तं समर्थाः संयोजकाः, अस्माकं परम पूज्याः जपसिद्धान्तानन्द महाभागाः। तेषां कृतेपि मम प्रणामान् निवेदयामि। स्वामिनः आत्मप्रियानन्द महाशयान्, महाराजान् प्रणम्य अहम् इतः विरमामि। नमस्कारः। धन्यवादः महोदयाय। महोदयः अद्य बहुषु कार्येषु व्यापृतः सन् अपि अद्य अस्माकम् आह्वानम् अङ्गीकृत्य अत्र उपस्थितः इति वयं कार्तज्ञं वहामः। प्रोफेसर देवनाथन् महाभागः पूर्वम् अस्माकम् अत्र विश्वविद्यालये साक्षात् असकृत् उपस्थितः। महोदयानाम् अस्मद् विश्वविद्यालये विभागे च विद्यते महती प्रीतिः। ते यदा तिरुपतौ श्री वेंकटेश्वर वैदिक विश्वविद्यालये कुलपतयः आसन् तदा अस्मद् विभागस्य महत् साह्यम् आचरितवन्तः। अत्र विद्यार्थिनः सम्यक् पठन्ति, शास्त्राध्ययनं भवति इति एकेनैव हेतुना। अन्येपि स्युः अवश्यं श्रद्धानिमित्ताः हेतवः, तथापि शास्त्र संरक्षणं सर्वदा भवतु। श्रीमद् विवेकानंद स्वामिनां नाम्नि अयं यज्ञः अविरतं प्रचलतु इति धिया महत् साह्यमाचरितं। तैः
सर्वदा एव अस्मत् स्वामी पादैः एतेषां मधुरः सम्पर्कः विद्यते। सर्वत्र कार्येषु स्वामिनः अपि क्वचित् तत्र गच्छन्ति। इमेपि महाभागाः समयं कथञ्चित् प्रकल्प्य उपस्थिताः भवन्ति इति अस्माकं महान् सन्तोषः। देवनाथन् महाभागैः सम्प्रति अत्र भूषणसारे विद्यमानानां प्रमुखानां तत्त्वानां संक्षेपतः परिचयः कारितः। दर्शनान्तरेषु विद्यमानानां मतभेदानां च समासतः कथनम्। आर्थिक परंपरा व्याकरणे या विद्यते तद्विषये सारभूतानि वचनानि उक्त्वा अत्र उद्घाटनसत्रे शोभा वर्धिता महोदयेन। लघुमञ्जूषायाः अपि अध्ययनं भवतु इति सम्यक् आशंसितम्। वस्तुतः महोदयः यद्यपि नव्यन्याये कृतभूरि परिश्रमः, किन्तु तस्य शास्त्राध्ययनस्य सीमा एव न दृश्यते। विशिष्टाद्वैत वेदान्ते तैः बहूनि वर्षाणि व्याख्यानं कृतमस्ति। भगवद् रामानुजाचार्याणां ब्रह्मसूत्राणां यद् श्रीभाष्यं विद्यते तस्य महतः ग्रन्थस्य श्रुतप्रकाशिका टीका विद्यते। तां टीकां सम्पाद्य प्रकाशितवन्तः इमे महाभागाः। महत् कार्यं तत् मेरुकृतिः। एवं भूताः विद्वांसः अत्र कथञ्चित् अद्य तैः तत्र बहवः कार्यक्रमाः आसन्। तैः प्रोक्तम् एवमस्ति, अहं कथम् आगन्तुं शक्नुयां न जाने इति। तथापि कथञ्चित् समयं प्रकल्प्य आगतवन्तः। महोदयाय स नमो वाकं हार्दिकाः धन्यवादाः। अहं गन्तुं शक्नोमि वा? आम्, अस्तु महोदय, अहं गन्तुं शक्नोमि भवताम् अनुमत्या? आम् आम् आम्, अहं पुनः आगच्छामि। यदा कदाचित् मम व्याख्यानं भवतु, अहं पुनः पुनः आगच्छामि। एवम्। इमम् अभ्याससत्रं निर्वर्तयति डॉक्टर नीरज कुमार भार्गव महोदयः। रामकृष्ण मिशन विवेकानंद मानित विश्वविद्यालये अत्र अस्मद् विभागे संस्कृत दर्शन विभागे सहायकाध्यापकत्वेन सेवानिरतः नीरजः व्याकरण नव्य न्यायादि शास्त्रेषु कृत भूरि परिश्रमः विद्वान्। काश्यां विद्वद्वराणां श्री पुरुषोत्तम त्रिपाठी महाभागानां सकाशात् व्याकरणम् अधीत्य महाभाष्यान्तम् अधीत्य डॉक्टर राजाराम शुक्ल महोदयानां सविधे नव्य न्यायञ्च पठित्वा शास्त्र सेवायां निरतः विद्यते। गुरु परंपरया शास्त्राणि अधिगम्य सर्वदा अध्यापने दत्तमतिः नीरज महाभागः स्वागत वचनैः सभाज्यते। अध्ययनम् अध्यापनं च पूजां मन्यमानस्य श्री नीरज भार्गव महोदयस्य वर्गाः सर्वत्र प्रसिद्धाः। न केवलं विद्यार्थिनः, अन्य संस्थासु सेवारताः शिक्षकाः च तस्य व्याख्यानं श्रोतुम् अहमहमिकया उत्सहन्ते। एवं भूतस्य विदुषः डॉक्टर नीरज कुमार भार्गव महोदयस्य हार्दं स्वागतं व्याहृत्य अस्मिन् उद्घाटन सत्रे किंचित् भाषताम् इति अनुरुन्धे।
अखंडं सच्चिदानंदं वन्देऽहं योऽखिलं जगत् चरीकर्ति बरीभर्ति संजरीहर्ति लीलया वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रुत्वा प्रणमामि मुहुर्मुहुः। नमः श्री यतिराजाय विवेकानंद सूरये सच्चित् सुखस्वरूपाय स्वामिने तापहारिणे। अत्र समुपस्थिताः रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य प्रतिकुलाधिपतयः शास्त्राणां संरक्षणे संवर्धने च प्रदत्तचित्ताः संस्कृतज्ञानां संस्कृतछात्राणां च आश्रयाः विश्वविश्रुताः यतयः श्री मदात्मप्रियानंद महाराजाः तेषां चरणयोः साष्टांगं प्रणामान् विनिवेद्य अत्र समुपस्थितान् रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभागस्य विभागाध्यक्षान् व्याकरणादि शास्त्रेषु कृतभूरि परिश्रमान् श्री जपसिद्धानंद महाराज पादान् नमस्कृत्य अपि च कर्नाटक संस्कृत विश्वविद्यालयस्य कुलपति महोदयान् पदवाक्य प्रमाणज्ञान श्री काई देवनाथन महोदयान् नमस्कृत्य अत्र अस्यां कार्यशालायां ये आचार्याः याः आचार्याः च अत्र सन्ति तान् अपि नमस्कृत्य अन्यान् सर्वान् अपि प्रणम्य अहं व्याकरणस्य छात्रः नीरज कुमार भार्गवः अस्मिन् विषये किञ्चित् यथामति समुपस्थापयामि। वयमत्र कार्यशालायां धात्वर्थ विषयम् आश्रित्य विचारं करिष्यामः। धात्वर्थ विषये नाना मतानि सन्ति। यथा प्राचीन नैयायिकानां मतं, नव्य नैयायिकानां मतं, मंडन मिश्राणां मतं मीमांसकेषु, प्रभाकर मिश्राणां मतं, गागा भट्टानां मतं, खंडदेवस्य मतं, वैयाकरणेषु प्राचीन वैयाकरणानां मतं, नव्य वैयाकरणानां च मतम् एवं बहूनि मतानि सन्ति। तेषु विषयेषु यथा विचारः वैयाकरण भूषणसारे विद्यते तथा अन्यत्र ग्रंथेषु नास्ति। संक्षेपेण धात्वर्थ विषये विचारः तत्र तत्र अस्ति। अतएव
वैयाकरणभूषणसारे अस्मिन् विषये विस्तरेण विचारः वर्तते। अतः अस्माभिः धात्वर्थ विषये चिन्तनाय वैयाकरणभूषणसारः स्थापितः अस्ति। अहम् अत्र यथामति यथाशास्त्रं स्वविचारान् वदिष्यामि। भवन्तः सर्वेपि वैयाकरणभूषणसारस्य कमपि एकं ग्रन्थं स्वीकृत्य वर्गेषु आगच्छन्तु। तत्र भवतां ये प्रश्नाः सन्ति तेषां समाधानम् अपि अहं यथामति करिष्यामि। अद्य समयः सञ्जातः अस्ति, तस्मात् विस्तरेण वयं परं विचारयिष्यामः। अद्य भवतां समेषां स्वागतं व्याहृत्य अहम् अत्रैव विरमामि। नमस्कारः। धन्यवादः नीरजकुमार महोदयाय। प्रसंगोचितं संक्षेपतः कथितं महोदयेन। विशेषतः ग्रन्थम् आदाय सिद्धाः उपविशन्तु श्रवणार्थम् इति यदुक्तम् इदम् अवधानमर्हति। यतः शास्त्रं कठिनं सुलभतया बुद्धिं न आरोहति। अतः ग्रन्थः आदौ सम्पादनीयः। यदि शक्यते पूर्वतः एव एकवारम् अवलोक्य यदि वर्गं प्रति आगम्यते तर्हि व्याख्यास्यमानाः विषयाः स्फुटाः भविष्यन्ति। अनेन वयम् अस्य उद्घाटनसत्रस्य समाप्तिं कुर्मः। ततः पूर्वं किञ्चित् वक्तव्यमस्ति। अयि भागग्राहिणः, भवन्तः प्रतिदिनम् उपस्थिताः भवन्तु, यथा काले प्रविशन्तु, निर्दिष्टसमयात् अन्ततः 5 निमेषान् पूर्वमेव अन्तर्जालमाध्यमेन अत्र समायान्तु। तेन श्रवणे मतिः सिद्धा स्यात्। अन्यच्च अभ्याससत्रम् इत्युक्तं वर्कशॉप। अभ्यासः क्रियते चेदेव अस्य नाम सार्थक्यं भजेत। वयं यथा कालं किंचित् अभ्यासकार्यं गूगल फॉर्म इत्यादि रूपेण प्रेषयिष्यामः। यावत् शक्यम् अध्ययन सामग्रीः अपि प्रेषयामः। इदं सर्वमपि भवतां वैद्युतपत्र संकेते ईमेल एड्रेस इत्यत्र प्रेष्यते। ये इदम् अभ्यासकार्यं पूरयन्ति अपि च प्रतिसायं यथा समयम् उपस्थिताः भवन्ति ते एव अन्त्ये प्रमाणपत्रभाजः भवेयुः। अत्र अवश्यं भवद्भिः अवधेयं क्वचित् भागग्राहिणः अन्त्ये अस्मान् पत्रद्वारा याचन्ते कृपया प्रमाणपत्रं व्यवस्थाप्यताम् इति। अस्तु, वस्तुतः अस्माभिः पूर्वतः एव व्यवस्थापितम् अस्ति। स्यात् क्वचित् अस्मत्पक्षतः प्रमादः इति विचिन्त्य वयं यदा परीक्षितवन्तः तदा अयं महाभागः अथवा महोदया एकम् एव वर्गं कृतवान् अथवा कृतवती। एवं भवति चेत् प्रमाणपत्रं न प्राप्यते। अतः एतद्विषये पूर्वतः एव अस्माभिः सूचितमत्र। प्रतिसायं ये समये उपस्थिताः भवन्ति अपि च प्रदत्तानि कार्याणि च पूरयन्ति ते एव अन्ते प्रमाणपत्रभाजः भवन्ति। यदा
नीरज भार्गव महोदयः व्याख्याति तस्मिन् समये यदि कश्चन प्रश्नः स्यात् सः साक्षात् वाग्यन्त्रं चालयित्वा कर्तुं शक्यः। मैक् इति वाग्यन्त्रं चालयित्वा तत्र प्रश्नः कर्तुं शक्यः। अयम् एकः विकल्पः। अपरः विकल्पः भवति भवतां यन्त्रेषु जवनिकायां तत्र संलापमञ्जूषा अस्ति, चैट बॉक्स इति अस्ति। तत्रापि प्रश्नाः विलिख्य स्थापयितुं शक्याः। तदा महोदयः यथोचितं विधास्यति। यदि स प्रश्नः तत्क्षणमेव समाधेयः स्यात् तथा करिष्यति, नो चेत् अधिकं जिज्ञासूनां चेत् पृच्छात् तद् अनन्तरं यथोचितरूपेण क्रियते। अतः तस्मिन् मुहूर्ते यदि प्रश्न समाधानं न स्यात्, अर्थबोधो न भवेदिति चेत् तदा एव साक्षात् पृच्छन्तु, नो चेत् प्रश्नान् विलिख्य स्थापयन्तु। एवम् उक्त्वा अनेनैव वचसा अहं विरमामि। अत्र उद्घाटनसत्रमिदं समाप्तिं गच्छति। पुनः भवतां सर्वेषां यथोचितं प्रीतिशुभाशयादिकं विधाय विरमामि। भगवत्कृपया अयम् अध्ययनरूपः यज्ञः निर्विघ्नतया प्रचलतु। अयम् आरम्भः सर्वेषां शुभाय भूयात्, सर्वेषां ज्ञानलाभाय भवतु इति च भगवती सम्प्रार्थ्यते। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।